विषयः तर्हि तद् पार्थिव इति शब्दः अभवत्। पार्थिवी इति शब्दस्य विषये अहं विवरणं कुर्वन् आसम्। पार्थिवी इत्यस्य किमस्ति? पृथिवी इति शब्दः। पृथिवी शब्दात् अन्यप्रत्ययः। अन्यप्रत्ययः भवति चेत् पुनः तत्र ञकारस्य पार्थिवी इति भवति। पार्थिवी इति भूत्वा किं भवति? मित्रा एतत् करोतु, मम स्क्रीन् शेरिङ्ग् करोतु। एतत् सर्वं भवान् पुरतः लिखित्वा स्थापयतु, तत् प्रतिदिनदायित्वं भवतः। यत्र भवान् उपविशति तत्र पुरतः लिखित्वा स्थापयतु। यथा 40 मिनिट्स् अनन्तरं एतत् कट् भवति, एतत् एण्टर् करणीयं। द्वितीयं तु स्टार्ट् यदा भवति सत्वरमेव स्क्रीन् शेरिङ्ग् पर्मिशन् दातव्यम् इति सर्वम्। एतत् सर्वं प्रतिदिनव्यवहारः इदानीं। तर्हि तत्र पार्थिवी इति अभवत्। अन्यप्रत्ययः आदिवृद्धि। तर्हि पार्थिवी पार्थिवी अ इति भवति। पार्थिवी अ इति भवति चेत् पुनः तत्र यस्य इति च इति अकारस्य इति सूत्रेण इकारलोपः। इकारलोपः भवति चेत् तत्र किं भवति? इकारलोपः भवति चेत् पार्थिव अ अन्यप्रत्ययः, पार्थिव अपार्थिव शब्दः। परन्तु अत्र वैशिष्ट्यं नाम पूर्वसूत्रे अकारः ञप्रत्ययः आसीत्, अत्र अन्यप्रत्ययः अस्ति चेत् तत्र स्त्रीत्वविवक्षायाम् एतस्य रूपे भेदः भवति। अर्थात् तत्र किं भवति? अन्यप्रत्ययः अस्ति इति कृत्वा तत्र किं भवति? तत्र ठिट्ठाणञ् इति सूत्रं भवति। ठिट्ठाणञ् द्वयस्य दग्नच् मात्र स्थायप् ढक् ढञ् कन्य कुरपः इति सूत्रम् अस्ति। स्त्रीप्रत्ययसूत्रं। स्त्रीप्रत्ययसूत्रं तत्र किं भवति? ङीप् इति प्रत्ययः भवति। तत्र ङीप् प्रत्ययः भवति। ङीप् प्रत्ययः भवति चेत् ईकारः अवशिष्यते। ईकारः तर्हि पार्थिव इति भवति। पार्थिव ई भवति चेत् पुनरेकवारं तत्र किं भवति? ईकारः भवति चेत् तत्र अन्यप्रत्ययः आसीत्, पार्थिव इति अस्ति, ई भवति, यस्येति च इति पुनः अकारस्य लोपः भवति। तर्हि पार्थिवी इति रूपं भवति। इति रूपद्वयम्। एकं तु पार्थिव इति पार्थिवा इति एकम् आकारान्तस्त्रीलिङ्गं रूपं, पार्थिवी इति एकम् ईकारान्तस्त्रीलिङ्गरूपम्। इति रूपद्वयम् एतस्य शब्दस्य भवति। तदेव पार्थिवा पार्थिवी इति अस्ति। पुनः अग्रिमं वार्तिकमस्ति देवाद्यञौ इति। अत्रापि एवमेव शब्दः एकः, देवशब्दः, प्रत्ययः द्वयं। तत्र के प्रत्ययाः भवन्ति? देवाद्यञौ इत्यत्र पश्यतु, वार्तिकस्य अर्थः अत्र दत्तः अस्ति। अहं तत्र मम कर्सर् भवन्तः द्रष्टुं शक्नुवन्ति। देवशब्दात् यञ् अन्य च प्रत्ययौ प्राग्दीव्यतीयेषु अर्थेषु वक्तव्यौ इत्यर्थः। किमस्ति? देवशब्दात् यञ् अन्य च प्रत्ययौ प्राग्दीव्यतीयेषु अर्थेषु। अर्थात् देवशब्दात् देवात् देवस्य अपत्यं वा भवतु, अपत्यादि, अहम् अपत्यमिति न वदामि, सन्दर्भानुसारं भेदः भवति। पूर्वप्राग्दीव्यतीयेषु अर्थेषु देवशब्दात् यञ्-प्रत्ययः अपि भवितुमर्हति, अन्यप्रत्ययः अपि भवितुमर्हति इति प्रत्ययद्वयं तत्र विहितमस्ति। यञ्-प्रत्ययः अन्यप्रत्ययः च। तर्हि तत्र एवमेवमस्ति। प्रक्रियां वयं शीघ्रमेव पश्यामः। देवस्य अपत्यादि इति प्रक्रिया भवति। देवशब्दः, देवशब्दात् यञ्-प्रत्ययः, ञकारस्य इत्संज्ञालोपः भवति, अन्तिमं हलन्त्यं, तेन देव य इति भवति। देव य इति प्रत्ययः, देव य इति स्थिते अत्रापि ङित् अस्ति। एतत् कामन्, एतत् सर्वत्र भवति, अग्रेपि सर्वत्र भवन्ति, एतादृशाः एव प्रत्ययाः भवन्ति। तर्हि यञ् भवति, ङित् अस्ति, आदिवृद्धि दैव या, दैव या इति भवति। दैव या भवति चेत् पुनः तस्मात् किं भवति? अकारस्य लोपः, यस्य इति अकारस्य लोपः, दैव या दैव्य, दैव्य इति भवति। दैव्यम् इति रूपं भवति। दैव्यं तत्र प्रथमं पुनः प्रातिपदिकसंज्ञा सुप्रत्ययः,
नपुंसकलिङ्गं रूपं तत्र दत्तमस्ति। नपुंसकलिङ्गं रूपं दत्तमस्ति कृत्वा तत्र किं भवति? सुप्रत्ययः, सुप्रत्ययस्य पुनः अमादेशः, अतो अमिपूर्वः इति पूर्वं यदा वयं ह्यः आश्वपतम् इति रूपं दृष्टवन्तः तद्वदत्रापि दैव्यम् इति रूपं भवति। इति एकं रूपं भवति। अपरं रूपं कोऽपि वदति वा? किं रूपमस्ति अग्रिमं? कः प्रत्ययः? अन्यप्रत्ययः। किञ्चित् प्रतिपादयतु रूपं कथं भवति इति। सिम्रन् भवती वदतु। देवस्य अपत्यं पुमान् इत्यर्थे दैवम् इति रूपं भवति। देव मस् इति स्थिते सुप्रोधातुप्रातिपदिकयोः इत्यनेन सुपः लुग् भवति। देव ऐन् इत्यत्र यस्येति च इत्यनेन पूर्वस्य अकारस्य लोपः। देव तद्धितेषु चामादेः इत्यनेन आदिबुद्धौ दैव अ दैव ततः सुबुत्पत्तौ दैव सु अतोम् इत्यनेन अमादेशे अमिपूर्व इति पूर्वरूपे दैवम् इति सिद्ध्यति। दैवमिति रूपं भवति। सरला प्रक्रिया। देव अ दैव अ यस्येति च इति अकारलोपः दैव अ दैव इति रूपं भवति। समानं। तर्हि देवशब्दादि रूपद्वयं किं किम् अस्ति? एकं तु दैव्यम्, अपरं तु दैवम् इति रूपद्वयं भवति तत्र इति अत्र उदाहरणानि। देवस्य अपत्यम् इति दैवम् इत्यपि देवस्य अपत्यं भवति, दैव्यम् इत्यपि भवति, अपत्यादि। पुनः अग्रिमम् अस्ति, अग्रिममपि वार्तिकमस्ति। किं वार्तिकमस्ति? बहिषष्टिलोपो यज्ञ च इति अस्ति। बहिषष्टिलोपो यज्ञ च। बहिषः तिलोपः यज्ञ च इति अस्ति। बहिषः तिलोपः यज्ञ च इति। बहिष् इति शब्दः कः शब्दः? बहिष् इति शब्दः। तत्र बहिस् इति शब्दस्य किं भवति? बहिः शब्दात् प्राग्दिव्यतीयेषु अर्थेषु किं भवति इति तत्र पश्यतु। बहिस् इति अस्ति। हाँ तो तू गे ना। बहिस् इति शब्दः सकारान्तम् अव्ययं भवति। बहिस् इति सकारान्तम् अव्ययं। तस्मात् प्राग्दिव्यतीयेषु अर्थेषु यञि प्रकृतेः तिलोपश्चेति वक्तव्यम् इति अर्थः। पश्यतु अत्र विधिद्वयम्। एतस्मिन् वार्तिके विधिद्वयं किं किम् अस्ति? एकं तु बहिस् इति शब्दस्य बहिस् इति शब्दात् किं भवति? बहिस् इति शब्दः कीदृशः? बहिस् इति सकारान्तम् अव्ययम् इति उक्तम्। अव्ययशब्दः एषः बहिस् इति। तस्मात् प्राग्दिव्यतीयेषु अर्थेषु यञ्प्रत्ययः भवति इति एकः नियमः। अपरः नियमः प्रकृतेः टि लोपः भवति। प्रकृतेः टि लोपः इत्युक्ते बहिस् इति शब्दस्य टि लोपः भवति। टि इत्युक्ते अचो अन्त्यादि टि। अचो अन्त्यादि टि तेः लोपः भवति। अचो अन्त्यादि टि इत्युक्ते अर्थात् तस्य अन्तिम स्वरः तदनन्तरं व्यञ्जनवर्णः इत्युक्ते बहिस् इति शब्दस्य टि इत्युक्ते तस्य अन्तिम इ अनन्तरं स इस् इति। तर्हि इस् इति भागस्य लोपः भवति। बह इति अवशिष्येत। अर्थात् एतेन वार्तिकेन विधिद्वयम्। एकं तु किमस्ति? यञ् प्रत्ययः। अपरं तु किं भवति? तेः लोपः, तिलोपश्च इति वक्तव्यम् इत्यर्थः। वार्तिकस्य अर्थः अत्र बालमनोरमायां दत्तमस्ति। बहिस् इति सकारान्तमव्ययम्। तस्मात् प्राग्दिव्यतीयेषु अर्थेषु यञि प्रकृतेः टिलोपश्च। प्रकृति इति बहिःशब्दः। बहिःशब्दस्य टिलोपः अपि वक्तव्यः इत्यर्थः। पश्यतु बाह्य इति। तत्र कः अर्थः? बहिः भवः इत्यविग्रहः। बहिः भवः। बहिः भवः इत्यर्थे बाह्य इति शब्दः।
बहिर्भवति बहिर्यत् किमपि भवति भवः इत्यर्थे बाह्य इति शब्दः तत्र किं भवति बहिस् इति शब्दः यञ् प्रत्ययः ञकारस्य लोपः बहिस् य अनेनैव वार्तिकेण किं भवति टेः लोपः तर्हि किं भवति बह य आदिवृद्धि बाह्य या बाह्य तदनन्तरं सुप्रत्यये रुत्वे विसर्गे बाह्यः इति तर्हि अत्र पश्यतु अत्र तत्र एकः विषयः अस्ति अत्र वस्तुतः सर्वत्र एतत् नास्ति टिलोपः न भवति एतदपि एकं व्याकरणविशेषः अत्र अस्ति यदा भसप्ञा अस्ति अत्र भसप्ञा अस्ति चेदेव तत्र टिलोपः भवति अव्ययानाम् एवम् अस्ति भसप्ञा अस्ति चेत् टेः लोपः भवति सामान्यतः परन्तु अत्र कश्चन नियमः अव्ययानां भमात्रे टिलोप इत्यस्य अनित्यत्वज्ञापनार्थम् इह टिलोपविधानम् इति अर्थात् सर्वत्र अव्ययानां विषये यदा टिलोपविधानार्थम् अन्यसूत्राणि अपि सन्ति तर्हि तत्र तेषां सूत्राणाम् अत्र प्रवृत्तिः सर्वदा भवितव्यम् इति नास्ति तदेव अनित्यत्वम् अस्ति अव्ययानां टेः लोपे अनित्यता अस्ति अन्यथा अत्र टिलोपः विशेषतया वक्तव्यम् इति नास्ति तद् अन्यथापि टिलोपं वयं कर्तुं शक्नुमः तर्हि अत्र विशेषतया टिलोपः सुवार्तिककारेण निर्दिष्टः तस्य आशयः एषः अस्ति अव्ययानां विषये सर्वदा टेः लोपः भवति इति नास्ति तत्र अनित्यता अस्ति कुत्रचित् भवति कुत्रचित् न भवति इति नियमः तद् दर्शयितुमेव आचार्यः अन्यथा तद् किं सूत्रमस्ति किं किं भवति तद्धित टिलोपविधायकं सूत्रं वदतु नस्तद्धिते टेः नस्तद्धिते टेः लोपः भवति खलु तत्र तु नान्तं नास्ति अस्तु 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 त्यजतु तं विषयं त्यजतु अहं वदामि अन्यसूत्रमस्ति वदामि परन्तु विषयः एषः सर्वदा एवं किं न भवेत् इति अर्थात् केवलं भसप्ञा अस्ति इति कृत्वा टिलोपः इति तत्र सर्वदा न भवति कुत्रचित् भवति कुत्रचित् टिलोपः न भवति इति दर्शयितुमेव आचार्यः तत्र किम् उक्तवान् इति टिलोपविधानं कृतवान् विशेषतया इत्यर्थः तेन किं पश्यतु तत्र आराद्भवः इत्यत्र पश्यतु आरातीयः इति एकं रूपं दृश्यते आराद्भवः इत्यर्थे तत्र पश्यतु आराद्भवः इत्यर्थे आरातीयः इति रूपे तत्र टिलोपः नास्ति आरादित्येव पूर्णमस्ति तस्य टिलोपः न जातः अस्ति आरातीयः इति रूपम् अनन्तरं पश्यामः वयं केवलम् अत्र सन्दर्भानुसारं तत्र मनोरमायाम् उक्तम् इति अहम् उक्तवान् तत्र पश्यतु आराद्भवः आरातीयः तत्र आरात् इत्यस्य टेः लोपः न जातः तर्हि अव्ययानां विषये तद्धितविषये यत्र टिलोपः सर्वदा भवति इति नास्ति तस्य अनित्यता अस्ति इति कुत्रचित् भवति कुत्रचित् न भवति सन्दर्भानुसारम् अस्माभिः द्रष्टव्यम् इत्यर्थः तदनन्तरम् इतोपि वार्तिकमस्ति तदपि उक्त्वा समापयामि ईकक् च इति ईकक् इत्यपि एकः प्रत्ययः भवति बहिः शब्दात् बहिषः ईकक् स्यात् प्रकृतेः टिलोपश्च इति वक्तव्यम् अर्ति ईकक् च इति वार्तिकस्य अर्थः अस्ति बहिषः बहिस् इति शब्दात् ईकक् इति प्रत्ययः भवति टिलोपः च भवति ईकक् इति प्रत्ययः ईकक् इति प्रत्यये ककारः इत् भवति इदानीम् अत्र किति च इति सूत्रस्य प्रवृत्तिः भवति पश्यतु अत्र ईकक् इति प्रत्ययः तद्धित प्रत्ययः ककारः इत् अस्ति ककारः इत् अस्ति तेन कारणेन अयं प्रत्ययः कित् प्रत्ययः ईकक् इति कित् प्रत्ययः
कित् प्रत्ययः भवति चेत् किं भवति तत्र किति च इति आदिवृद्धिः भवति तर्हि बहिस् ईकक् ककारस्य लोपः बहिस् अनन्तरम् ईक टिलोपः तर्हि बह ईक आदिवृद्धि बाह ईक मिलित्वा बाहीक इति शब्दः भवति बाहीकः इति शब्दः तत्र उदाहरणार्थं तत्र उक्तः बाहीकः इति शब्दः पश्यतु ईकच्छ बाहीकः बहिर्भवः इत्येव अर्थः बहिर्भवः इत्येव अर्थे बाहीकः इत्यपि रूपमस्ति तर्हि रूपद्वयं बहिर्भवः इत्यर्थे एकं तु किमस्ति बाह्यः इति रूपमस्ति अपरं तु बाहीकः इति रूपमस्ति इति रूपद्वयं तत्र इति बाहीकः इति वार्तिकमस्ति अहं पश्यामि वयम् अहमत्र समापयामि इदानीम् एकनिमेषः श्वः भवती वदतु भवतां कोऽपि अन्यः वर्गः अस्ति प्रातःकाले 6:30 सार्धसप्तवादने